तान्तु वो जलदश्यामाः सारङ्गज्याघातकर्कशाः त्रैलोक्यमण्डपस्तम्भाः चत्वारो हरिबाहवः। लक्षणा विषये यत् प्रयोजनं भवति तदाधृत्य विचारः प्रचलति स्म। यत्र उक्तं यत् प्रयोजनं क्वचित् गूढं भवति क्वचिच्च अगूढं भवति। तत्र प्रयोजनस्य गूढता कुत्र भवति एतद् विषये एकं पद्यम् उदाहृतं। मुखं विकसितस्मितम् इत्यादि। अत्र विकसित शब्दः, वसित शब्दः, समुच्छलित शब्दः एवं आपास्त संस्था शब्दः, मुकुलित शब्दः, मोदते इति शब्दः इति शब्दाः ये सन्ति ते लाक्षणिकाः सन्ति। येषां कः लक्ष्यार्थः? किं च यत्र प्रयोजनं गूढं वर्तते एतद् विषयेपि पूर्वम् उक्तम्। अत्र कः लक्ष्यार्थः, किं प्रयोजनम् इति विषये टीकाकाराः अनेकधा प्रतिपादयन्ति, किन्तु एतत् तत्र सामान्यं वर्तते यत् प्रयोजनस्य अत्र निगूढत्वं वर्तते। सहृदयमात्रेण वेद्यत्वं प्रयोजने अस्ति। अत्र विकसित शब्दः विकासवत् पुष्पं बोधयति अभिधया, किन्तु स्मितं पुष्पं नास्ति। अतः तत्र विकासधर्मः अनुपपन्नः। अतः मुख्यार्थबाधे जाते लक्षणया यत्र प्रसृतत्वं लक्ष्यते। प्रसृतं वर्तते, विस्तृतं वर्तते, स्मितं यस्मिन् एतादृशं मुखम् अस्ति। विकसिते पुष्पे अपि प्रसारः भवति, एवं स्मितेपि प्रसारः वर्तते। स्मितं हि प्रसृतं तत्र अस्ति। तर्हि प्रसृतं स्मितं यस्मिन् तन्मुखम् इति लक्ष्यार्थः जातः। तदनन्तरं विकासधर्मवति पुष्पे यत् रमणीयत्वं वर्तते, लोकोत्तराया रमणीयता वर्तते, आह्लादकता वर्तते, एते धर्माः अत्र स्मिते प्रतीयन्ते। स्मितं लोकोत्तराह्लादजनकं सौरभवत्समाकर्षकं वर्तते इति व्यङ्ग्यार्थः अत्र भवति। स व्यङ्ग्यार्थः सहृदयमात्रेण वेद्यः अस्ति, अतः गूढता वर्तते। एवं वसित वक्रिम इति उक्तं, तर्हि वक्रिमणि वसितत्वम् असंबद्धं वर्तते। यतो हि वशीकरणं चेतनस्य धर्मः, तेन अत्र वक्रिमणः प्रेक्षिते संबंधः लक्ष्यते। वक्रिमा तत्र प्रेक्षिते आयत्तः वर्तते, अधीनः वर्तते, नित्य संबद्धः वर्तते।
तर्हि नित्यसम्बद्धरूपः अर्थः अत्र लक्ष्यः भवति वसितशब्देन। तो वसितः अस्ति, नित्यसम्बद्धः अस्ति, वक्रिमा यस्मिन् एतादृशं प्रेक्षितं वर्तते, दर्शनं वर्तते। एवं यः आयत्तः अधीनः भवति, वशीकृतः भवति, स वशीकर्त्रा नित्यसम्बद्धः भवति। एवं अत्र लक्षणा प्रयोज्य बोधः जातः। प्रेक्षिते वक्रिमा नित्यसम्बद्धा वर्तते, वक्रता नित्यसम्बद्धा वर्तते। एतेन प्रेक्षिते युक्तानुरागित्वं ध्वन्यते। वक्रायां हि दृष्टौ अनुरागजनकता भवति। काचित् नायिका वक्रया दृष्ट्या यदि पश्यति तर्हि सा अनुरागं जनयति। वक्रायां दृष्टौ तत्र रागजनकत्वं भवति। तो युक्तानुरागित्वं यदस्ति, रागजनकत्वं यत् वर्तते, रमणीयत्वं यत् वर्तते, एवं च सकलवशीकारित्वं यत् प्रतीयते, तदेव अत्र व्यङ्ग्यम् अस्ति। इत्थम् अत्रापि प्रयोजनं गूढं वर्तते, सहृदयमात्रेण विद्यत्वात्। एवं समुच्छलित विभ्रमा इत्यत्र विभ्रमे समुच्छलनधर्मः बाधितः वर्तते। समुच्छलनधर्मः हि द्रवपदार्थवृत्तिः भवति। तो समुच्छलित शब्देन अत्र उल्लसित रूपः अर्थः लक्ष्यते। अर्थात उल्लसिता भवन्ति विभ्रमाः, हावभावाः, यतः सा गतिः वर्तते। एवं हावभाव समुच्छलनेन गतौ सकलवशकारित्वं ध्वन्यते। एवं अपास्त संस्था मतिः वर्तते। अत्र अपास्त संस्था इति शब्देन मतौ अनेक विषय ग्राहित्वं लक्ष्यते। मतिः या वर्तते नायिकायाः, सा अनेक विषयग्राहिणी अस्ति। एकत्र मतिः बुद्धिः न तिष्ठति इति अर्थः अत्र लक्ष्यते। तेन अनुरागातिशयः अत्र ध्वन्यते। एवं स्तने मुकुलितत्वस्य आरोपः कृतः। मुकुलितत्वं कुड्मलधर्मः, पुष्पधर्मः, कलिकाधर्मः तत्र वर्तते। अतः अत्र मुकुलित शब्देन अत्र उद्भिन्नत्वरूपः अर्थः लक्ष्यते। उद्भिन्नौ स्तः स्तनौ यस्मिन् एतादृशम् उरः वर्तते, वक्षस्थलं वर्तते, तर्हि लाक्षणिकः बोधः जातः। उद्भूतस्तनं नायिकायाः वक्षस्थलं वर्तते। तत्र
कलिकायां यथा कठोरत्वं भवति, पुष्पावस्थातः विकसितावस्थातः यथा कठोरत्वं भवति, तथैव स्तने अत्र कठोरत्वं यदस्ति तत् कठोरत्वं लक्ष्यते, अर्थात कलिकावत् कठोरौ स्तनौ स्तः, कलिकावत् ह्रस्वाकारौ स्तनौ स्तः इति लक्ष्यार्थः भवति। स्तने कठोरत्वस्य प्रतीत्या तत्र आलिङ्गनयोग्यतारूपः धर्मः अतिशयेन व्यञ्जनया तत्र प्रतीयते। तो आलिङ्गन योग्यत्वम् अत्र अस्ति व्यङ्ग्यार्थः। एवं तत्र मोदते इति वर्तते। तो मोदते शब्देन अर्थात तरुणिमोद्गमः अनियन्त्रितः वर्तते, अनिर्बन्धः प्रवर्तते। अनियन्त्रितः तरुणिमोद्गमः अस्यां प्रवर्तते इति लक्षणया बुध्यते। व्यञ्जनया च अत्र स्पृहणीयत्वं, मनोहरत्वम् इत्यादयः धर्माः प्रतीयन्ते। एवं टीकाकाराः लक्ष्यार्थान् गूढ़व्यङ्ग्यार्थान् प्रयोजनरूपान् व्यङ्ग्यार्थान् च अनेकधा प्रतिपादयन्ति। अत्र प्रयोजनं सहृदयैकमात्र ज्ञेयत्वात् गूढ़ं वर्तते इति आशयः अस्ति। अगूढ़स्य उदाहरणं दत्तम् अस्ति। श्रीपरिचयात् जडायपि भवन्ति अभिज्ञा विदग्धचरितानाम्, उपदिशति हि कामिनीनां यौवनमदः एव ललितानि। अत्र उक्तं यत् ये जडाः भवन्ति मूर्खाः, तेषाम् उपरि यदा श्रियः लक्ष्म्याः कृपा भवति तदा तेपि विदग्धचरितानां ज्ञातारः भवन्ति, तेपि विद्वांसः इव आद्रियन्ते। अग्रे अस्ति यौवनमदः यः वर्तते स एव ललितानि हावभावान् कामिनीनाम् उपदिशति। अत्र उपदेशो नाम हितबोधक वचन प्रयोगः। एतत् तव हितं वर्तते, एतत् अहितं वर्तते, एवं वक्तुं शक्यते यत् हिताहित ज्ञापकं यत् वचनं तदेव उपदेशः उच्यते। अत्र हिताहित ज्ञापक शब्द प्रयोग रूपः अर्थः अचेतने यौवनमदे बाधितः वर्तते, अतः लक्षणा अत्र प्रवर्तते। अतः लक्षणया आविष्कार रूपः अर्थः लक्ष्यते। यौवनमदः ललितानि आविष्करोति इति अत्र लक्ष्यार्थः प्रतीयते। लक्षणा प्रयोज्यः शाब्दबोधः यत्र भवति। हिताहित ज्ञापक शब्द प्रयोक्तृत्व धर्मः उपदेशे न संभवति, अतः लक्षणया अत्र आविष्करोति इति आविष्कार रूपः अर्थः लक्षणया प्रतीयते। अत्र अनायासेन
शिक्षादानम् अनायासेन ललितानाम् आविष्करणम् आविष्कारातिशयः वा अत्र व्यङ्ग्यार्थः वर्तते। एष व्यङ्ग्यार्थः सहृदयेनापि असहृदयेनापि वाच्यवत् ज्ञातुं शक्यते। अतः अत्र आविष्कारातिशय रूपम अनायास शिक्षा दान रूपम वा यत् वर्तते प्रयोजनम तत्प्रयोजनम व्यंजनया बोध्यम यदस्ति तत्प्रयोजनम अगूढ़म वर्तते। यतो हि सहृदयेन असहृदयेनापि च तत्प्रयोजनम ज्ञातुं शक्यते। इत्थम् अत्र प्रयोजनं द्विविधम् उक्तम्, गूढ़म् अगूढ़ं च। काव्यलक्षणे शब्दार्थो इत्यत्र शब्दस्य प्रथमः सन्निवेशः वर्तते। तर्हि शब्दः अलङ्कारशास्त्रे कः भवति, कतिविधः भवति, एतदर्थम् एव द्वितीयोल्लासः प्रारब्धः। एवं अत्र लक्षणा विचारिता। एषा लक्षणा यस्मिन् शब्दे भवति स शब्दः लाक्षणिकः उच्यते। यथा पूर्वम् उक्तं संकेतितार्थबोधकत्वं साक्षात् संकेतितार्थबोधकत्वं यत्र शब्दे भवति स शब्दः वाचकः उच्यते। तत्र अभिधा व्यापारः भवति, संकेतितार्थ विषयः व्यापारः अभिधा व्यापारः भवति। अत्र लक्षणायाः आश्रयः यः वर्तते शब्दः स लाक्षणिकः उच्यते। तदेव अग्रे ग्रंथे अस्ति तद्भुर्लाक्षणिकः। अत्र शब्दः इति संबध्यते। तो तस्याः लक्षणायाः भूः आश्रयः तदाश्रयः शब्दः लाक्षणिकः। यस्मिन् शब्दे लक्षणा भवति सा आरोपिता अस्ति। एषा लक्षणा यत्र शब्दे भवति स शब्दः लाक्षणिकः उच्यते, लक्षकः अपि वक्तुं शक्यते। एवं अत्र लाक्षणिक शब्दस्य लक्षणम् उक्तम्। यह शब्दः मुख्यार्थबाधादौ सति मुख्य संबद्धम् अर्थम् उपस्थापयति। लक्षणा व्यापारेण उपस्थापयति स लाक्षणिकः। एवं लाक्षणिक शब्दस्य लक्षणं काव्य प्रकाशे पूर्णं भवति, तन्निरूपणं पूर्णं भवति। अग्रिमः ग्रंथः वर्तते। स अग्रिमः ग्रंथः अस्ति तत्र व्यापारो व्यंजनात्मकः। अत्र तत्र इति शब्देन तत्शब्देन प्रयोजनं परामृश्यते। तर्हि अर्थः भवति तत्र तस्मिन् प्रयोजने प्रयोजने व्यापारः यः शब्दस्य भवति स शब्दस्य स व्यापारः व्यञ्जनारूपः भवति। तत्र इत्यत्र सप्तम्यर्थे त्रल प्रत्ययः वर्तते। अतः सप्तमी यत्र विषये वर्तते। अतः प्रयोजन विषयकः लाक्षणिक शब्दगतः व्यापारः व्यञ्जनारूपः एव भवति। व्यञ्जना एव आत्मा स्वरूपं यस्य
स व्यञ्जनात्मकः। भावोऽयं वर्तते यत् लाक्षणिके शब्दे प्रयोजनबोधकतापि अस्ति, किन्तु लाक्षणिकः शब्दः प्रयोजनं व्यञ्जनाव्यापारेण उपस्थापयति, न तु लक्षणया इति तात्पर्यं वर्तते। तर्हि अग्रे उच्यते कुतः कस्मात् कारणात् तत्र गंगायां घोष इत्यादौ तटगते शैत्यपावनत्वादौ व्यञ्जनात्मकः एव व्यापारः भवति। तर्हि उच्यते यस्य प्रतीतिमाधातुं लक्षणा समुपास्यते फले शब्दैकगम्येऽत्र व्यञ्जनान्नापरा क्रिया। अत्र अर्थः अस्ति कि यस्य प्रयोजनस्य शैत्यपावनत्वादि प्रयोजनस्य प्रतीतिं बोधम आधातुं श्रोतरी जनयितुं लक्षणा समुपास्यते। लक्षणा नामिका वृत्तिः आद्रीयते वक्त्रा तस्मिन् फले तत्फल विषये व्यञ्जनात् अपरा मने व्यञ्जनां विहाय अन्या क्रिया व्यापारः न भवति। तत्फलं भवति कीदृशं तो शब्दैकगम्ये लाक्षणिके नैव शब्देन फलं गम्यं भवति। यथा गंगायां घोषः इत्यत्र गंगापदेन लक्षणया यदा तटः उपस्थाप्यते तदा तटे गंगागत शैत्यपावनत्वादि धर्माणां प्रतीतिः भवति। यदि अभिधा व्यापारेण तटः उपस्थाप्यते, तटशब्देन यदि तटः उपस्थाप्यते तर्हि तटशब्देन गम्ये तटे शैत्यपावनत्वस्य नियमेन प्रतीतिः न भवितुम् अर्हति। तटे गंगा तटे घोषः इति कथनेन तटे केवलस्य गंगासम्बन्धस्य प्रतीतिः भवति, न तु तत्र गंगागतस्य शैत्यपावनत्वादेः धर्मस्य प्रतीतिः भवति। अतः उक्तं प्रयोजनं यत् भवति तत् लाक्षणिकेनैव शब्देन गम्यं भवति, किन्तु लाक्षणिक शब्दस्य तत्र प्रयोजनरूपार्थे व्यञ्जना व्यापारः वर्तते। तत्र अन्यः व्यापारः अभिधा व्यापारः अथवा लक्षणा व्यापारः न संभवति। वक्ता लक्ष्ये अर्थे यत् प्रयोजनं बोधयितुं लक्षणया शब्दस्य प्रयोगं करोति तत्र लाक्षणिकेनैव शब्देन बोध्ये फले व्यञ्जना भिन्ना क्रिया व्यञ्जनातः भिन्नः व्यापारः न भवति इति अर्थः अस्याः कारिकायाः वर्तते। तदेव वृत्तौ लिख्यते प्रयोजनप्रतिपादयिषया प्रयोजनं प्रतिपादयितुं बोधयितुं या इच्छा वर्तते वक्तरि तया प्रयोजन प्रतिपिपादयिषया वक्ता तटे शैत्यपावनत्वादि
धर्मरूपं प्रयोजनं बोधयितुम् इच्छति। अतः स्वगतप्रयोजनप्रतिपिपादयिषया यत्र वक्त्रा लक्षणया शब्दप्रयोगः क्रियते। लक्षणाविशिष्टः लाक्षणिकः शब्दः प्रयुज्यते। लक्षणया शब्दप्रयोगः तत्र न अन्यतः अन्यस्मात् शब्दात् वाचक शब्दात् तत्प्रतीतिः मने तस्य शैत्यपावनत्वादेः प्रतीतिः न भवति, अपितु तस्मादेव शब्दात् तस्मादेव लाक्षणिकादेव शब्दात् प्रतीति भवति। किंतु लाक्षणिक शब्दस्य अत्र प्रयोजने व्यंजनातिरिते व्यंजनां विना अन्यः कश्चन व्यापारः नास्ति। तो न चात्र व्यंजनादिरिते अन्यः व्यापारः। एवं काव्यप्रकाशे यत् प्रकरणं प्रारब्धं वर्तते तत्र प्रयोजनस्य व्यंजना विषयता प्रतिपाद्यते। लक्षणास्थले यत्र प्रयोजनं प्रतीयते तत्प्रयोजनं लाक्षणिक शब्दनिष्ठ व्यंजना व्यापारेणैव विषयीक्रियते। व्यंजना व्यापारजन्यः बोधः भवति। व्यंजना व्यापारजन्या प्रयोजनोपस्थितिः भवति इति तात्पर्यं वर्तते। तर्हि पुनः प्रश्नः जातः यत् यभिधा व्यापारः एव कथं न तटे शैत्यपावनत्वादीन् बोधयति। तर्हि उच्यते नाभिधा समयाभावात्। अभिधा संकेतितम् अर्थं बोधयति, किंतु गंगा शब्दस्य तटे प्रतीयमानाः ये पावनत्वादयः धर्माः सन्ति ते संकेतिताः न सन्ति। यदि तटे पावनत्वादयः धर्माः प्रत्यक्षेण अनुमानादिना वा प्रमाणेन ज्ञाताः भवेयुः तदा तत्र गंगा शब्दस्य संकेतः कर्तुं शक्यते। गंगा शब्दस्य गंगा नद्यां संकेतः भवति, यतो हि गंगा नदी तत्र श्रोतुः संकेतः ग्रहीतुः प्रत्यक्ष विषयः भवति। शब्दस्य हि संकेतः तस्मिन्नेव अर्थे भवति यः अर्थः केनापि प्रमाणेन ज्ञातः भवति। किंतु तटे शैत्यपावनत्वादयः ये धर्माः ते प्रत्यक्षादि प्रमाणेन न साक्षात्कृताः सन्ति। अतः तटगतत्वेन पावनत्वादौ गंगा शब्दस्य संकेतः एव नास्ति। क्वचिदपि संकेतग्राहकेन न उक्तं यत् गंगा शब्दस्य अर्थः भवति तटगतं पावनत्वादि इति। अतः समयस्य पावनत्वादौ संकेतस्य अभावात् शब्दः अभिधा व्यापारेण तटगतान् पावनत्वादि धर्मान् उपस्थापयितुं न शक्नोति। यतो हि अभिधा संकेतितार्थमात्रे नियंत्रिता वर्तते, नियमिता वर्तते।
तो न अभिधा पावनत्वादि बोधने समर्था अस्ति तत्र कारणं वर्तते समयस्य अभावात्। समय शब्दस्य अत्र अर्थः संकेतः वर्तते, अतः संकेतस्य अभावात्। तदेव वृत्तौ प्रतिपाद्यते गंगायां घोषः इत्यादौ ये पावनत्वादयः धर्माः सन्ति, पावनत्वादयः धर्माः तटादौ प्रतीयन्ते, तटादिनिष्ठत्वेन ये प्रतीयन्ते, तत्र तटादिनिष्ठत्वेन प्रतीयमानेषु पावनत्वादि धर्मेषु तत्र गंगादि शब्दाः न संकेतिताः सन्ति। अतः अभिधा प्रयोजन बोधने समर्था नास्ति। अतः अभिधा भिन्नेन केनचित् व्यापारेणैव प्रयोजनं बोधयितुं शक्यते इति लभ्यते। तर्हि पुनः प्रश्नः भवति, तर्हि अभिधा भिन्नः स व्यापारः भवतु, लक्षणा एव भवतु, लक्षणा एव प्रयोजनं कथं न प्रतिपादयेत्, प्रयोजनस्य लक्षणा विषयता कथं न स्यात् इति प्रश्नः भवति। अस्य उत्तरं दीयते यत् हेत्वभावात् न लक्षणा, हेतूनाम् अभावात् लक्षणा अपि तटगतान् पावनत्वादि धर्मान् प्रतिपादयितुं समर्था नास्ति, शक्ता नास्ति। लक्षणायाः हेतवः के सन्ति? तर्हि पूर्वम् उक्तं मुख्यार्थबाधः, तत्सम्बन्धः, रूढिप्रयोजनयोः अन्यतरच्च इति त्रयः हेतवः सन्ति। तो मुख्यार्थबाधादित्रयं लक्षणायाः हेतुः भवति। तो हेत्वभावान्न लक्षणा, तो लक्षणाया हेतुः कः पदार्थः? तर्हि वृत्तौ लिख्यते मुख्यार्थबाधादित्रयं हेतुः। तर्हि प्रयोजन रूपार्थ बोधने मुख्यार्थबाधः एवं तत्संबंधः रूढ़ि प्रयोजनयोः अन्यतरच्च कथम नास्ति इति अग्रिमया कारिकया प्रतिपाद्यते। लक्ष्यं न मुख्यं नाप्यत्र बाधो योगः फलेन नो न च प्रयोजनमेतस्मिन् न प्रयोजनमेतस्मिन् न च शब्दः स्खलद्गतिः। यदि तटगतः शैत्यपावनत्वादिः लक्षणया बोधनीयः स्यात् तर्हि लक्षणायाः हेतुः मुख्यार्थबाधः अपेक्षितः। यथा गंगा शब्दस्य प्रवाह विशेष रूपः वाच्यार्थः बाधितः, तत्र हि घोषाधिकरणत्वं प्रत्यक्षं बाधितं, तर्हि तत्र मुख्यार्थबाधः वर्तते। गंगा शब्दस्य मुख्यः अर्थः तत्र प्रवाह विशेषः, तत्र तु घोषाधिकरणत्वस्य बाधः जातः, अतः मुख्यार्थबाधः तत्र अस्ति, ततः लक्षणा प्रवृत्ता। तथैव यदि प्रयोजनं लक्षणीयं स्यात्
तर्हि तत्र पूर्वं कस्यचन मुख्यस्य अर्थस्य बाधा अपेक्षिता, कस्यचन अर्थस्य बाधा अपेक्षिता भवति। यथा तटे लक्ष्ये ततः पूर्वस्य प्रवाह विशेष रूपस्य मुख्यार्थस्य बाधा अस्ति, तथैव प्रयोजनं यदि लक्षणीयं तर्हि प्रयोजनात् पूर्वं यः ज्ञातः अर्थः वर्तते तत्र बाधः भवेत्, सोऽर्थः मुख्यार्थः एव स्यात्, तदैव लक्षणा भवितुम् अर्हति। किन्तु प्रयोजनं यदि लक्ष्यं स्वीक्रियते तर्हि तटरूपः यः अर्थः पूर्वं प्रतीतः स तटरूपः अर्थः मुख्यार्थत्वेन मन्तव्यः, किन्तु तटरूपः अर्थस्तु लक्ष्यः वर्तते, स मुख्यार्थः एव नास्ति। बाधस्तु दूरे तिष्ठतु, लक्षणाया हेतु वर्तते बाधा, किंतु कस्य अर्थस्य बाधा, तर्हि मुख्यार्थस्य यत्र मुख्यत्वं भवेत्, यत्र अभिधोपस्थाप्यत्वं भवेत् तस्य बाधा अपेक्षिता भवति। अत्र तु तटरूपः यः अर्थः वर्तते स तु मुख्य एव नास्ति, तत्र अभिधोपस्थाप्यत्वं नास्ति, अपितु लक्षणोपस्थाप्यत्वं तत्र वर्तते, अतः तत्र मुख्यत्वम् एव नास्ति। तर्हि बाधस्तु दूरे भवतु। अत्र तदेव उक्तं कि लक्ष्यं यत् वर्तते यत्र तटं तत्तटं मुख्यं नास्ति। गंगा शब्दस्य मुख्यार्थः नास्ति, तटे मुख्यत्वं वास्तवं नास्ति, अतः बाधस्तु दूरे भवतु। पुनः कश्चित् यदि एवं वदेत् कि तटेपि मुख्यत्वं स्वीकरणीयं, यतो हि मुख्यार्थ संबंधः तत्र वर्तते, सामीप्य संबंधः अस्ति, अतः प्रवाहगतं यत् मुख्यत्वं वर्तते तदेव मुख्यत्वं कथंचित् तटेपि आरोपणीयम्, एवं तटोपि मुख्यार्थः भवेत्। मुख्यार्थ प्रवाह संबद्धत्वेन प्रवाहगतं यत् मुख्यत्वं वर्तते तदेव मुख्यत्वम् अत्र आरोपणीयं, त आरोपितं मुख्यत्वं तटे भवतु नाम। तर्हि कथं भवता उच्यते यत् लक्ष्यं मुख्यं नास्ति इति पूर्वपक्षः वक्तुं शक्नुयात्। तर्हि कथयति नापि यत्र बाधः, अत्र यदि कथंचित् तटे मुख्यत्वं स्वीक्रियेत तर्हि तत्र तटे बाधः नास्ति, तटरूपः अर्थः बाधितः नास्ति, यतो हि तटे तु घोषाधिकरणत्वम् उपपन्नम् एव वर्तते। तटगतं घोषाधिकरणत्वं केनापि प्रत्यक्षादि प्रमाणेन विरुद्धं नास्ति, अतः अत्र बाधा एव नास्ति। प्रवाहे तु घोषाधिकरणत्वं प्रत्यक्षादि प्रमाणेन विरुद्धं जातम्, अतः तत्र अन्यः अर्थः तटः रूपः अर्थः लक्ष्यते, किंतु अत्र तु घोषाधिकरणत्वं बाधितं नास्ति, तस्मात् कारणात् अत्र बाधः अपि नास्ति, एवं मुख्यार्थ बाधः नास्ति तटे। तो मुख्यार्थ बाधा भावेन प्रयोजनस्य लक्ष्यता लक्षणा बुद्धिता कथं भवेत्, लक्षणा यत्र न प्रवर्तते। तो लक्ष्यं न मुख्यं न अपि यत्र बाधः, तर्हि
लक्षणायाः द्वितीयः हेतुः वर्तते मुख्यार्थेन सम्बन्धः। लक्षणया यः अर्थः उपस्थाप्यते तस्य अर्थस्य मुख्यार्थेन सह सम्बन्धः भवेत्। यथा तटरूपः अर्थः गंगापदेन लक्षणया उपस्थाप्यते तत्र तटरूपे अर्थे गंगा शब्द मुख्यार्थस्य प्रवाह विशेषस्य सामीप्य संबंधः अस्ति। किंतु अत्र यदा प्रयोजनं लक्षणया वेद्यं स्वीक्रियते तर्हि एवं च तटे कथंचित् तुष्यतु दुर्जन इति न्यायेन मुख्यार्थ बाधोपि स्वीक्रियेत तर्हि तटरूपस्य मुख्यार्थस्य पावनत्वादि धर्मेण लक्ष्यत्वेन अभिमतेन अर्थेन संबंधः नास्ति। तटरूपस्य मुख्यार्थस्य मुख्यार्थत्वेन स्वीकृतस्य तटरूपस्य अर्थस्य पावनत्वादि धर्मैः संबंधः एव नास्ति। तदेव उच्यते योगः फलेन नो, फलेन पावनत्वादि रूपेण धर्मेण तटस्य संबंधः एव नास्ति। अतः मुख्यार्थ संबंध रूपोपि हेतुः यः वर्तते लक्षणायाः सोत्र नास्ति इति प्रतिपादितम्। एवं अस्याः कारिकायाः पूर्वार्धेन मुख्यार्थ बाध रूपस्य हेतोः मुख्यार्थ संबंध रूपस्य च हेतोः अभावः प्रतिपादितः यत्र वर्तते। किंच प्रयोजनम् अपेक्षितं भवति, किमपि प्रयोजनम् अपेक्ष्य एव लक्षणया शब्दस्य प्रयोगः भवति। तो यदि शैत्यपावनत्व रूपं प्रयोजनं लक्ष्यं स्वीक्रियते, लक्षणा विषयता तत्र स्वीक्रियते, तर्हि तत्र अन्यत् किं प्रयोजनं भवेत्। यथा तटस्य लक्षणा विषयता यदा स्वीकृता तत्र तटे शैत्यपावनत्वबोधनं प्रयोजनत्वेन स्वीकृतं। पावनत्वादयः धर्माः तत्र बोधनीयाः सन्ति। तथैव शैत्यपावनत्वादिकम् अपि यदि लक्ष्यं भवेत् तर्हि शैत्यपावनत्वादौ लक्ष्ये अपि लक्षणायाः किंचित् प्रयोजनम् अवश्यं भवेत्, किंतु तत्र किंचित् अन्यत् प्रयोजनं नास्ति। अतः अस्ति न च प्रयोजनम् एतस्मिन्। तो एतस्मिन् शैत्यपावनत्वादौ किमपि प्रयोजनं नास्ति। लक्ष्यत्वेन अभिमते प्रयोजने नास्ति किमपि अन्यत् प्रयोजनम्। अतः प्रयोजनस्य लक्ष्यत्वे प्रयोजने लक्षणायाः प्रवृत्तौ यत् हेतुत्रयम् अभिप्रेतं मुख्यार्थबाधः तत्संबन्धः प्रयोजनं च तत् नास्ति। अतः प्रयोजनं लक्षणा विषयः भवितुं नार्हति। किंच अन्यत् प्रतिपाद्यते, शब्दे लक्षणा तदैव आश्रीयते यदा शब्दः कमपि अर्थं बोधयितुं समर्थः न भवति। यथा गंगा शब्दः
प्रवाह विशेषे संकेतितः वर्तते। अतः प्रवाह विशेष रूपस्य अर्थस्य बोधने गंगा शब्दस्य या गतिः अस्ति, अर्थबोधकता शक्तिः या वर्तते, सा स्खलिता न भवति। अर्थात गंगा शब्दः प्रवाह विशेष बोधने समर्थः अस्ति, किंतु गंगा शब्दस्य तट विशेष रूपेण अर्थेन संबंधः संकेत रूपेण क्वचित् पूर्वं ज्ञातः नास्ति। गंगा शब्दः तटं वस्तुतः न जानाति, तत्र संकेताभावात्। तो गंगा शब्दः तटरूपार्थ प्रतिपादने स्खलद गतिकः वर्तते। अर्थात गंगा शब्दे तटबोधन शक्तिः या वर्तते सा स्खलिता भवति। गंगा शब्दे सामर्थ्यं नास्ति तटरूपस्य अर्थस्य बोधनस्य। अतः तत्र तटरूपार्थ बोधनाय गंगा शब्दे लक्षणा स्वीक्रियते। किंतु गंगा शब्दः एव शैत्यपावनत्वादि रूप प्रयोजन बोधने समर्थः अस्ति। अतः गंगा इति कथनेन शैत्यपावनत्वादि नाम प्रतीतिः भवति। अतः शैत्यपावनत्वादीनां प्रतिपादने गंगा शब्दस्य गतिः अर्थबोधकता शक्तिः स्खलिता नास्ति। अतः लक्षणायाः अवसरः अत्र न वर्तते। स्खलदगतिकत्वं शब्दे लक्षणा प्रवृत्तौ कारणं भवति। शब्दः यभिधयायम् अर्थं बोधयितुं समर्थः न भवति, तस्य अर्थस्य बोधनाय लक्षणा आश्रियते। तस्खलन्ती वर्तते गतिः अर्थबोधकत्व शक्तिः यस्य स स्खलद गतिः। अत्र गंगा शब्दः नास्ति। प्रयोजन रूपार्थ प्रतिपादने स्खलद गतिः शब्दः गंगा शब्दः नास्ति, किंतु तट रूपार्थ प्रतिपादने स स्खलद गतिः वर्तते। अतः तट रूपार्थ प्रतिपादने लक्षणा आश्रियते, किंतु प्रयोजन रूपार्थ प्रतिपादने स्खलत गतित्वाभावेन लक्षणा तत्र न आश्रयनीया। ऐसा वर्तते कारिका। तत्र वृत्तौ लिख्यते कि यथा गंगा शब्दः स्रोतसी सबाधः भवति, स्रोतो रूपेऽर्थे बाधितः भवति, तत्र घोषाधिकरणत्वात् संभवात् इति यस्मात् कारणात् तटं लक्षयति। तद्वत् यदि तटेपि सबाधः स्यात्, यदि तटेपि गंगा शब्दः सबाधः, तत्र घोषाधिकरणत्वस्य घोषाधिकरणत्वस्य बाधे सति गंगा शब्दः सबाधः स्यात्, तत्प्रयोजनं लक्षयेत्, तदा प्रयोजनं लक्षणया बोधयेत्। किंच न च तटं मुख्योऽर्थः नाप्यत्र बाधः, न च गंगा शब्दार्थस्य तटस्य गंगा शब्दस्य अर्थः यः वर्तते लक्ष्यः तटः, तस्य पावनत्वाद्यैः लक्षणीयैः अर्थात् लक्षणीयत्वेन अभिमतैः पावनत्वादिभिः संबंधः अपि नास्ति। किंच प्रयोजने नापि प्रयोजने लक्ष्ये शैत्यपावनत्वादौ प्रयोजने लक्ष्ये सति किंचित् प्रयोजनम् अपि तत्र अन्यत् नास्ति। नापि गंगा शब्दः तटमिव प्रयोजनं प्रतिपादयितुम् असमर्थः। यथा गंगा शब्दः तटं प्रतिपादयितुम् असमर्थः आसीत्, अतः तटबोधनाय तत्र गंगा शब्दे लक्षणा स्वीक्रियते। तथैव प्रयोजन
प्रयोजनं प्रतिपादयितुं गंगा शब्दः असमर्थः नास्ति, समर्थः वर्तते। तो यस्य अर्थस्य बोधने समर्थः भवति शब्दः तत्र लक्षणा न स्वीकरणीया। अत्र एकः प्रश्नः भवितुम् अर्हति यत् मुख्यार्थबाधः एवं च शब्दस्य स्खलद्गतित्वम् अर्थप्रतिपादने सामर्थ्याभावः एतद्वयम् एकमेव वर्तते अथवा भिन्नं वर्तते। तो यदि मुख्यार्थबाधः स्खलितगतित्वं च एतद्वयम् अभिन्नमेव भवेत् तदा तो न च शब्दः स्खलद्गतिः इति कथनस्य आवश्यकता एव न भवति। अतः प्रतीयते यत् मुख्यार्थबाधः भिन्नः वर्तते एवं च स्खलद्गतित्वं शब्दे यत् भवति अर्थप्रतिपादना सामर्थ्यम् एव स्खलद्गतित्वम् अस्ति, तत् अन्यत् अस्ति। अतः माणिक्यचंद्रेण संकेतटीकायां लिख्यते यत् वाच्याभिप्रायेण हि मुख्यार्थबाधः लक्ष्याभिप्रायेण तु स्खलद्गतित्वम् इति महान् अनयोः भेदः। अर्थात भेदः अस्ति। लक्ष्य तट प्रतिपादने गंगा शब्दे यत् असामर्थ्यं वर्तते तदस्ति स्खलद्गतित्वम्। गंगा शब्द गता या अभिधा शक्ति ही अस्ति, अभिधा रूपम यत् सामर्थ्यं वर्तते तत् तट प्रतिपादने नास्ति। अतः तट विषयकं यत् शब्दस्य असामर्थ्यम् अर्थात अभिधायाः असामर्थ्यं तद्वर्तते स्खलद्गतित्वम्। और मुख्यार्थबाधस्य तु सम्बन्धः वाच्येन सह वर्तते, यतो हि गंगा शब्दस्य वाच्यः यः प्रवाह विशेषः तत्र प्रवाह विशेषेण घोषाधिकरणत्वस्य बाधा संबद्धः वर्तते। प्रवाहे ही घोषाधिकरणत्वं न भवति। एवं मुख्यार्थ बाधः वाच्य संबद्धः वर्तते। एवं च शब्दस्य स्खलद्गतित्वं लक्ष्य संबद्धं वर्तते। लक्ष्य विषयकं स्खलद्गतित्वं भवति शब्दे। एवं च वाच्य संबद्धः मुख्यार्थबाधः तत्र भवति। अतः द्वयोः अत्र भेदः भवति। अनेन सिद्धं यत् शब्दः यम् अर्थम् अभिधया बोधयितुं न शक्नोति एवं च मुख्यार्थबाधादि अपि भवति तत्र तस्य एव अर्थस्य बोधनाय लक्षणा स्वीक्रियते। किंतु शब्दः यम् अर्थम् अभिधया बोधयितुं न समर्थः, मुख्यार्थबाधादि अपि न भवति, तत्र शब्दे लक्षणा भिन्नः अभिधा भिन्नः कश्चन व्यापारः व्यञ्जनानामा व्यापारः स्वीकरणीयः इति अभिप्रायः वर्तते। तर्हि गंगा शब्दः व्यञ्जनया एव तटगतान् धर्मान् पावनत्वादीन् बोधयति। अतः वैयञ्जनिकः बोधः भवति पावनत्वादि धर्म विशिष्टे तटे घोषः। तदनन्तरं तटे पावनत्वादि धर्म प्रतीत्या घोषेपि पावनत्वादयः धर्माः सन्ति इति प्रयोजन परंपरा तत्र
भवति। इत्थं प्रयोजनं व्यञ्जनाव्यापारेणैव गम्यं भवति इति अर्थः भवति। पुनः यदि कश्चित् वदेत् यत् लक्षणायाः प्रवृत्तौ तृतीय हेतोः यः अभावः उक्तः स अभावः नास्ति, यतो हि शैत्यपावनत्वादि लक्ष्यत्वेन स्वीकरणीयं, तत्रापि किंचित् प्रयोजनान्तरं बलात् कल्पनीयम्। यथा तटे लक्ष्ये शैत्यपावनत्वादयः प्रयोजनत्वेन कल्पिताः, तथा शैत्यपावनत्वादीनां लक्ष्यत्वे तत्र शैत्यपावनत्वादौ लक्ष्ये सति किमपि अन्यत् प्रयोजनं स्वीकरणीयं। तर्हि उच्यते एवं यदि प्रयोजन परंपरा कल्प्यते तर्हि अनवस्था दोषः स्यात्। या अनवस्था प्रकृतस्य प्रतीतिं न जनयति। अत्र प्रस्तुता वर्तते प्रतीतिः तटे पावनत्वादीनां प्रत्ययः, किन्तु अनवस्थावशात् यत्र तटे प्रकृतस्य पावनत्वादि धर्मस्य प्रतीतिः न भवेत्, ततः अनवस्था दोष भयात् प्रयोजने प्रयोजनान्तरस्य कल्पना कर्तुं न शक्यते। तदेव अग्रे उक्तम् एवमप्यनवस्था स्यात् या मूलक्षयकारिणी, मूलस्य एव क्षयं कर्तुं शीलं यस्या वर्तते सा अनवस्था दोषः स्यात्। तदेव उच्यते एवमपि प्रयोजनं चेत् लक्ष्यते तत् प्रयोजनान्तरेण अपि लक्ष्यते। तद्यदि शैत्यपावनत्वादि लक्ष्यत्वेन स्वीकरणीयं तर्हि अन्यत् प्रयोजनं तत्र स्वीकरणीयं, तत्रापि लक्ष्यत्वेन स्वीकरणीयं प्रयोजनस्य प्रयोजनान्तरस्य, तत्रापि पुनः प्रयोजनान्तरं कल्पनीयम् इति। तदपि प्रयोजनान्तरेण इति प्रकृता प्रतीतिकृत अनवस्था स्यात्। अनवस्थायाः लक्षणं मम्मटेन प्रतिपादितं प्रकृतस्य अप्रतीतिं या जनयति सा प्रकृता प्रतीतिकृत एव दोषः अनवस्था वर्तते। अत्र प्रकृता प्रतीतिः वर्तते तटे पावनत्वादि धर्माणां प्रतीतिः। तो एवं यदि प्रयोजन परंपरा कल्प्यते तर्हि प्रकृता या प्रतीतिः वर्तते, पावनत्वादीनां तटगतत्वेन या प्रतीतिः वर्तते, तस्याः अकृत असाधिका अनवस्था आपते। ततः अनवस्था दोषवशात् प्रयोजने प्रयोजनान्तरं कल्पयितुं न शक्यते। इत्थं लक्षणास्थले प्रयोजनं यत् भवति तत् गूढं भवति, अगूढं च भवति। गूढं प्रयोजनं तत्उच्यते यत् केवलेन सहृदयेनैव ज्ञायते, अगूढं तु तत्उच्यते यत् सहृदयेन असहृदयेन च सर्वेण ज्ञातुं शक्यते। किन्तु एतद्विधम् अपि प्रयोजनं शब्दनिष्ठ व्यञ्जना व्यापार विषयः भवति। प्रयोजने न लक्षणायाः हेत्वभावात् न लक्षणायाः विषयता भवति। एवं संकेताभावेन अभिधा विषयतापि न भवति। तर्हि एवं साधितं यत् प्रयोजनं तु व्यञ्जन व्यापार गम्यमेव। एवं प्रयोजनस्य लक्ष्यतायाः निराकरणं मम्मटेन कृतम्। पुनः यत्र अपरः पक्षः भवति, पूर्वपक्षः नै प्रयोजनमपि लक्ष्यत्वेन स्वीकरणीयं। गंगा शब्दस्य केवले तटे लक्षणा न स्वीकरणीया,
अपितु शैत्यपावनत्वादि विशिष्टे तटे लक्षणा स्वीकरणीया। अतः सत्यपावनत्वादि विशिष्टः एव तटः लक्ष्यः भवेत्। तत्र लक्ष्यकुक्षौ प्रयोजनं प्रविष्टम्, अतः प्रयोजनस्यापि लक्षणा बोध्यता संभवति इति अपरः पूर्वपक्षः आगच्छति, तस्यापि निराकरणं क्रियते।